ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अच्सन्धिप्रकरणं पठन्तः स्मः। अस्मिन्नपि प्रकरणे प्रकृतिभावविचारः अस्माभिः पठ्यमानः वर्तते। तत्र गतपाठे अस्माभिः ये विचाराः पठिताः तान् एकवारं स्मरामः। गतपाठे वयं तावत् तत्र अदसोमात् इति सूत्रे माद् ग्रहणं नाम मात् इति पदस्य ग्रहणं कुतः कृतं वर्तते इत्यस्मिन् विषये विचारं कृतवन्तः। तत्र च मात् ग्रहणं सूत्रे अपेक्षितम् अन्यथा अमुके अत्र इत्यस्मिन् प्रयोगे विद्यमानः यः एकारः अमुके इत्यत्र अदसशब्दात् यः निष्पन्नः तस्यापि प्रगृह्यत्वं स्यात्। अमुके अत्र इत्यत्र च पूर्वरूपं स्यात्। पूर्वरूपस्य अभावः स्यात्, पूर्वरूपं न स्यात्। अतः अत्र प्रकृतिभावः न भवतु, प्रकृतिभावस्य निवारणं भवतु, तदर्थं सूत्रे मातग्रहणं क्रियते। मातग्रहणसामर्थ्यादेव इदुदेद्विवचनं प्रगृह्यम् इत्यस्मात् सूत्रात् तत्र एत् इत्यस्य अनुवर्तनं न भवति। कुतः? यतः मकारात् परतः कुत्रापि शब्दस्य निष्पन्नेषु रूपेषु एकारः न श्रूयते। अतः सूत्रे मात् इति पदस्य ग्रहणं क्रियते। अयञ्च विषयः अस्माभिः पूर्वोत्तरपक्षैः विस्तरेण पठितः। व्याख्यात्रा ये तत्र विषयाः उपस्थापिताः ते विषयाः अस्माभिः सविस्तरं तत्र ज्ञाताः। ततः परं प्रगृह्य संज्ञा विधायकम् अन्यत् सूत्रम् अस्माभिः पठितं शे इति। एतेन सूत्रेण तत्र वेदविषये सुपां स्थाने यः शे इति आदेशः क्रियते, सुपां सुलुक् पूर्वसवर्णाच्छयाटाड्याया जालः, सः शे इति आदेशः विवक्षितः वर्तते। स एव वस्तुतः अयं शे इति। अस्य प्रगृह्यसंज्ञा उच्यते वेदे। अस्मे इन्द्रा बृहस्पति इत्यादि प्रयोगाणाम् अनुशासनाय। एवञ्च तत्र अयमपि भ्रमः व्याख्यात्रा वारितः यद् वैदिकप्रक्रियायाः इदं सूत्रं कुतः अत्र आनीय उपन्यस्तम् इति चेत् तत्र पदपाठसमये पदकारैः अस्मे इति यः पाठः क्रियते सः पाठः तु आधुनिकः एव भवति, अनार्षश्च भवति। अतः तादृश अवस्थायाम् अस्य प्रगृह्यसंज्ञा भवतु, तदर्थम् अस्य सूत्रस्य अपेक्षा अथवा एतेन सूत्रेण शे इत्यस्य प्रगृह्यसंज्ञा उच्यते। तत्रापि नाम पदपाठे अपि वैदिकमन्त्रे तु प्रगृह्यसंज्ञा अस्ति एव। अतः इति एतावान् विषयः अस्माभिः गतपाठे पठितः। तदधुना वयम् अग्रिमं सूत्रं प्रगृह्यसंज्ञाप्रकरणस्य पठामः। प्रगृह्यसंज्ञाप्रकरणस्यास्य
अग्रिमं सूत्रम् एवं भवति। निपात एका जना इति। किमस्मिन् सूत्रे कथितं तदस्माभिः अस्य सूत्रस्य विवरणं ज्ञात्वा विवरणं दृष्ट्वा ज्ञास्यते। आदौ पदपरिचयं प्राप्स्यामः। सूत्रे तत्र त्रीणि पदानि सन्ति। एकं पदं वर्तते निपातः, द्वितीयं पदं वर्तते एकाच्, तृतीयं च पदं वर्तते अनाङ् इति। एवञ्च आहत्य अस्मिन् सूत्रे त्रीणि पदानि सन्ति। प्रथमं पदं प्रथमाविभक्तेः एकवचने भवति निपातः। निपातः च नाम कः भवति इति वयं जानीमः एव। कुतः? यतोहि तत्र प्राग्रीश्वरान् निपाताः इति सूत्रम् अस्माभिः पूर्वं पठितं। समग्रस्य निपातप्रकरणस्य च अष्टाध्याय्यां तत्र तानि सूत्राणि अथवा निपातप्रकरणसम्बद्धानि यानि सूत्राणि वर्तन्ते तेषु अस्माभिः सकृद्दृष्टिपातः तत्सूत्रपठनवेलायामेव कृतः आसीत्। प्राग्रीश्वरान् निपाताः इति। अतः अष्टाध्याय्याम् एते निपाताः क्व सन्ति इति वयं जानीमः। ततः द्वितीयं पदं पश्यन्तु अत्र सूत्रे एकाच्। तस्य विग्रहः कथयिष्यते, व्याख्यात्रा कथयिष्यते। अनाङ् इत्यस्यापि विग्रहः कथयिष्यते। अतः व्याख्यानम् अनुसरन्तु। किं कथयति? प्रगृह्यम् इत्यनुवर्तते। नाम प्रगृह्यम् इत्यस्य अनुवृत्तिः अत्र भवति। कस्मात् सूत्रात्? ईदूदे द्विवचनं प्रगृह्यम् इत्यस्मात् सूत्रात्। ततः कथयति पुंलिङ्गतया च विपरिणम्यते। लिङ्गविपरिणामः अपि भवति। विपरिणामो नाम परिवर्तनं, लिङ्गपरिवर्तनमपि भवति। कथं? व्याख्यानात्। यतः अत्र निपातः उक्तः वर्तते, स च पुंलिङ्गे, सः प्रगृह्यः अपेक्षितः। एतेन ज्ञायते यत् प्रगृह्य इति शब्दः विशेष्य निघ्नः। पूर्वम् ईदूदेदन्तम् इत्युक्तम्, अतः तत् प्रगृह्यम्। ततः तत्र अदसोमात् इत्यत्र सूत्रार्थकरणसमये किमुक्तं तत् पश्यन्तु। अस्मात् परौ ईदूतौ तौ प्रगृह्यौ। इदानीम् अत्र उच्यते, वक्ष्यते अयं प्रगृह्यः। कः? सः तु ज्ञास्यते कः सः प्रगृह्यः। अतः प्रगृह्य शब्दः अयं विशेष्य निघ्नतां भजते इति विषयः स्फुटतां गच्छति। अर्थात् विशेष्यस्य लिङ्गानुसारं, विशेष्यस्य विभक्तिवचनानुसारम् अस्य विभक्तिलिङ्गवचनानि भवन्ति इति अर्थः। समीचीनम् इति तत्र उच्यते। भवतु। अतः एव उक्तवान् व्याख्याता पुंलिङ्गतया च विपरिणम्यते। इतः विषयः आरब्धः आसीत्, लिङ्गविषयः। भवतु। एकाचित्यस्य विग्रहं प्रस्तौति। किं कथयति तत् पश्यन्तु। एकश्चासौ अच्छ इति कर्मधारयः। अत्र कर्मधारयसमासः वर्तते। एवं खलु? अग्रे अस्माभिः सूत्रमपि पठिष्यते एकं पूर्वकालैकसर्वजरत्पुराणनवकेवलाः समानाधिकरणेन। तत्र एकशब्दस्य समासः उक्तः वर्तते। यद्यपि संख्यावाचकः शब्दः कर्मधारयं न प्राप्नोति दिक्संख्यसंज्ञायां, परन्तु विशेषविधानसामर्थ्यात् कर्मधारयः भवति। एकश्चासौ अच्छ एकाच्
तद्विषये समासप्रकरणे स्पष्टता भविष्यति। सद्यः अत्र कर्मधारयः वर्तते इति बुद्धौ स्थापनीयम्। कर्मधारयः नाम तत्पुरुषभेदः, तत्पुरुषः समानाधिकरणः कर्मधारयः इत्युच्यते। तद्वयम् अग्रे द्रक्ष्यामः। सम्यक्। इतोपि तृतीयं पदम् अस्ति खलु, किम्? अनाङ्। तस्य विग्रहः कथं कर्तव्यः इति चेत् न आङ् अनाङ् एवं रीत्या विग्रहः कर्तव्यः। तत्र नै तत्पुरुषः। समीचीनम्। एवञ्च तत्र सूत्रार्थः द्रष्टव्यः अस्ति। कथयति तदाह, अर्थात् सूत्रार्थम् आह। किं कथयति? एको जित्यादिना। पश्यन्तु, मूलं पश्यन्तु। एकः अच् निपातसंज्ञः, किं कथयति? एकः अच् निपातः, नाम तादृशः निपातः यः एक अच् रूपः भवति। अच् नाम स्वरः। एकस्वररूपः यः भवति सः निपातः। विभज्य पठन्ति चेत् एकः अच् निपातः, नाम तादृशः निपातः यः एक अजात्मकः एव अस्ति, अर्थात् एकस्वरात्मकः एव भवति। स्वरद्वयं तत्र नास्ति, किमपि अन्यत् व्यञ्जनं तत्र नास्ति, केवलं तस्य तत्र एक एव स्वरः कश्चन स्यात्। तादृशः निपातः तेषु एकाच् रूपेषु निपातेषु वदति अग्रे, सः निपातः आङ्वर्जः स्यात्। सूत्रार्थे एव अवधानं कुर्वन्तु। नाम आङ् इत्यपि एकाच् निपात एव। कुतः? तस्य ङकारस्य इत् संज्ञा भवति, आ इत्येव अवशिष्यते। अतः तत्र आ इत्येव अवशेषे सः आ इति यः आङ्ः सकाशात् लब्धः, नाम आङ् इत्यस्य इति संज्ञां कृत्वा यः आ अस्माभिः प्राप्तः, तस्य तु प्रगृह्यसंज्ञा न भवति। तस्य निपातस्य प्रगृह्यसंज्ञा न भवति। एतदेकम् आङ् इति निपातं त्यक्त्वा, अत्र च आङ् इत्यत्र च ङकारः अपि अस्ति इति भ्रमः मास्तु। कुतः? अनुबन्धविनिर्मुक्तस्य एव वयं ग्रहणं कुर्मः। एषः ङित् अस्ति। उपदेशः, अतः उपदेशे हलन्त्यम्, उपदेशे अन्त्यं हलित् स्यात् इत्यनेन ङकारस्य इत् संज्ञा भवति। अतः कः अवशिष्यते? आ इत्येव अवशिष्यते। समीचीनम्। अतः अत्र आ इत्यस्य निषेधः क्रियते। नाम एतम् एकम् आङ्म्, अर्थात् आङ् इत्यस्य अवशिष्यते यः आ, एतम् एकम् आङ्ं विहाय अन्ये ये निपाताः एकस्वररूपाः तेषां प्रगृह्यसंज्ञा भवति इति सूत्रस्य अर्थः। अयमेव च आशयः मूले यदुक्तम्। एकः अच् निपातः, कीदृशः सः निपातः? आङ्वर्जः प्रगृह्यः स्यात्। तस्य प्रगृह्यसंज्ञा भवति इत्यर्थः। समीचीनम्।
तत्र कथयति अग्रे उदाहरति किं पश्यन्तु इ विस्मये इति उ वितर्के इति तर्हि तत्र पश्यन्तु किं कथयति व्याख्याता इ इति चादित्वात् निपातः अस्माभिः पूर्वं पठितं खलु चादयो सत्त्वे अद्रव्यार्थाश्चादयः इति निपातसंज्ञकाः भवन्ति इति तत्र प्राग्रीश्वरान् निपाताः एतत् सूत्रसमनन्तरमेव सूत्रं संज्ञाप्रकरणे पठितमासीत् भवन्तः स्मरेयुः एवं खलु अतः मूले उदाहरणानि दत्तानि इ विस्मये नाम इ इति यः निपातः वर्तते तस्य अर्थमेव कथयन्नस्ति आदौ इ इति यः निपातः वर्तते सः विस्मयार्थे भवति विस्मयः नाम आश्चर्यम् उ वितर्के उ इति यः निपातः अस्ति चादिषु यः पठ्यते सः तत्र वितर्कार्थे भवति विशिष्टः तर्कः वितर्कः कथयति व्याख्याता इ इति चादित्वान् निपातः उक्तं तदनन्तरं स च आश्चर्ये वर्तते इत्यर्थः अग्रे कथयति इ इन्द्रः उ उमेशः इति तर्हि कथयति मूले उदाहरणमेव पश्यन्तु इ इन्द्रः इति तत्र इन्द्रः पुरतः आगतः यदि तर्हि विस्मयः जातः इ इन्द्रः अतः तदा मुखात् यः निपातः उपयुज्यते इ आश्चर्यार्थे तस्य निपातस्य तत्र प्रगृह्यसंज्ञा भवति प्रगृह्यत्वात् सन्धिकार्यं न भवति अर्थात् इ इन्द्र इत्यत्र सवर्णदीर्घः न भवति अन्यथा ईन्द्र इति स्यात् एवमेव मूले पश्यन्तु द्वितीयम् उदाहरणम् उ उमेशः तत्र उ इति वितर्के इत्युक्तं खलु उ उमेशः तर्हि उ इति वितर्कार्थोऽपि अस्ति अन्येपि अर्थाः भवन्ति एतेषां तत्र व्याख्याता कथयन्नस्ति पश्यन्तु इ इन्द्रः उ उमेशः अग्रे कथयति इ इति उ इति निपातः सम्बोधने मूले किमुक्तम् इ विस्मये उ वितर्के तदपि अस्ति अङ्गीकुर्मः परन्तु येषां निपातानाम् एक एव अर्थः अथवा समानः एव अर्थः भवति इत्यपि नास्ति एतेषां प्रसङ्गानुरोधेन अथवा परम्परानुरोधेन अथवा संस्कृतप्रयोगपरिपाट्यनुरोधेन तत्र भिन्नाः भिन्नाः अर्थाः भवितुम् अर्हन्ति तत्र नास्ति क्लेशः विशेषेण तत्र कोशाः अपि द्रष्टव्याः संस्कृते लौकिकः वैदिकः व्यवहारः अपि द्रष्टव्यः यत्र एतेषां येषु च अर्थेषु एते निपाताः निर्दिष्टाः भवन्ति अतः कथयति इ इन्द्रः उ उमेशः नाम इ इति उ इति निपातः सम्बोधने अपि वर्तते इत्यर्थः तर्हि इ इन्द्रः उ उमेशः इति खलु उक्तं तर्हि तत्र उमेशस्य अथवा इन्द्रस्य सम्बोधनं नास्ति तथा यदि स्यात् तर्हि तु इन्द्र उमेश इत्यनयोः द्वयोः अपि सम्बोधने विभक्तेः श्रवणं न भवेत् यतः सम्बोधनस्य एकवचने विभक्तिः न श्रूयते यथा प्रथमाविभक्तेः एकवचने रामः इति भवति परन्तु सम्बोधने राम हे राम इत्येव भवति अतः कस्यचन अन्यस्य सम्बोधनं कुर्वन् इ अरे हे इन्द्रः अस्ति नाम अत्र इन्द्रः अस्ति इत्यादि रूपेण वा तत्र वाक्यस्य सङ्गतिः कर्तव्या आम् विस्मयार्थः वितर्कार्थः अपि स्वीकर्तुं शक्यते
यथा इ इन्द्रः नाम साक्षात् पुरतः इन्द्रः आगतः। इन्द्रः कोऽपि भवितुमर्हति। मम तत्र कश्चन सुहृदपि इन्द्रः भवितुमर्हति। देवतानां राज्ञः नाम अपि इन्द्रः भवति। वेदे तत्र इति परमैश्वर्ये इति धातोः सिद्धः इन्द्रशब्दः ईश्वरस्यापि वाचकः भवति। बहवः अर्थाः भवितुमर्हन्ति। अतः सः इन्द्रः दृष्टश्चेत् विस्मयः जातः। तदा मुखात् एवं निर्गच्छति, इ इन्द्रः, अरे इन्द्रः अस्ति नाम आश्चर्यमेव जायते। तदा क्वचित् वितर्के अपि भवितुमर्हति। उमेशः अर्थात् कश्चन अस्माभिः जनः दृष्टः, तेन सह कदाचिदेव परिचयः जातः, पूर्णतया स्मरणं नास्ति एषः जनः कः। तदा तं दृष्ट्वा सकृत्बुद्धौ आलोचयितुं शक्नुमः, नाम एवं वितर्कं कर्तुं शक्नुमः। उमेशः खलु, नाम भवान् उमेशः एव किल, एवं रीत्या तादृशसमये उ इति एतादृशः शब्दः निपातरूपः यः मुखात् निर्गच्छति अथवा संस्कृते व्यवह्रियते तस्य प्रगृह्यसंज्ञा भवति इत्यर्थः। समीचीनम्। अतः भिन्नभिन्नप्रसङ्गे सः अर्थः यः प्रसिद्धः वर्तते तेषां निपातानां सः अर्थः ग्राह्यः इत्यर्थः। सम्यक् अग्रे कथयति। उभयोरपि एकाच्त्वात् नाम इ उ अनयोः एकाच्त्वं वर्तते। एकश्चासौ अच् इति उक्तमेव। निपातत्वाच्च निपातसंज्ञा अपि वर्तते। चादयो सत्त्वे चादिगणे अनयोः अन्तर्भावः भवति। अतः प्रगृह्यत्वात् न सन्धिः नाम निपात एकाजनाङ् इत्यनेन सूत्रेण प्रगृह्यसंज्ञा भवति। प्रगृह्यसंज्ञाकारणात् सन्धिः न भवति इत्यर्थः। सम्यक् अग्रे कथयति। अनाङ् इत्यत्र ङकारानुबन्धस्य प्रयोजनमाह इति। आम्, एकमेकम् उदाहरणम् एतेन प्रस्तुतं। तत्र भवन्तः वृत्तिग्रन्थं यदि पश्यन्ति तत्रापि एतादृशानि उदाहरणानि सन्ति। तत्र एवमपि उदाहरणमस्ति। अपेहि, तत्र अ इत्यपि स्वीकृतः वर्तते निपातः, सोऽपि सम्बोधने अपि प्रयुज्यते। अपि च अपक्राम एवमपि वृत्तौ उदाहरणं दत्तम्। इ इन्द्रं पश्य, उत्तिष्ठ एतादृशेषु सम्बोधने भवितुम् अर्हति। इ अरे अथवा हे पश्य इन्द्रम्, इ इन्द्रं पश्य, उत्तिष्ठ तत्र सम्बोधने उक्तवान् खलु व्याख्याता, नाम उत्तिष्ठ हरे क्षन्तव्यः, अरे अथवा भोः उत्तिष्ठ इति अर्थः। इ इत्यस्य अन्येपि बहवः अर्थाः सन्ति, यथा सम्बोधन जुगुप्सा विस्मयादयः। एवमेव अ इ उ ए ऐ ओ औ एतेपि निपाताः सन्ति सर्वे। एतेषां सर्वेषां सम्बोधनम् इत्यपि अर्थः भवति, नाम सम्बोधनार्थे अपि एते प्रयुज्यन्ते इत्यर्थः। सम्यक्। ततः अग्रे कथयति। केचन विचाराः इदानीं विशिष्टाः अत्र वर्तन्ते, ते ध्यानेन श्रोतव्याः। किं कथयति व्याख्याता। उभयोरपि एकाच्त्वात् निपातत्वाच्च प्रगृह्यत्वान् न सन्धिः। नाम सन्धिकार्यं न भवति इति अस्माभिः सर्वं दृष्टमेव। अतः इ इन्द्रः ईन्द्रः इति न भवति। उमेशः ऊमेशः इति सवर्णदीर्घयुक्तं रूपं न भवति इत्यर्थः। परन्तु सन्धेः अभावः एव सर्वदा तिष्ठति इति अस्माभिः ज्ञातम्। सम्यक् अग्रे कथयति। अनाङ् इत्यत्र ङकारानुबन्धस्य प्रयोजनम् आह। निषेधः उक्तः खलु एकः, कः? अनाङ्। तस्य विग्रहः कथं कृतः अस्माभिः? न आङ् अनाङ्।
तत्र ङकारानुबन्धः योजितः, नाम ङकारात्मकः अथवा ङकाररूपः अनुबन्धः योजितः, अर्थात् ङकारः इतसंज्ञकः वर्णः स्वीकृतः वर्तते। अग्रे इतः यः विचारः आरभ्यते ततः पूर्वम् एकं विषयं कथयामि। सः विषयः अवधाने स्थापनीयः। आ इति यः निपातः दृश्यते खलु, सः द्विविधः वर्तते। एकस्तु प्रादौ पठितः, प्रादिषु पठितः, प्रपरापसम् इत्यादिषु, सः ङित् अस्ति। एकः अपरः अपि अस्ति, चादिषु वा अन्यत्र निपातेषु सः पठितः, सः केवलः आ अस्ति। समीचीनम्। एकः अस्ति ङित् आङ्, एकः अस्ति अङित् आ इति। उभयोः आ इत्येव अवशिष्यते, सत्यम्। आङः अपि ङकारस्य इतसंज्ञां विधाय आ इत्येव अवशिष्यते। यः भिन्नः वर्तते आ इति निपातः तस्मिन्नेव अर्थे अथवा भिन्नार्थे, तत्र अनुबन्धः नास्ति, तत्र केवलः आ इत्येव अस्ति। सम्यक्। एवं तर्हि तत्र एतयोः द्वयोः तत्र विशिष्टः अर्थः कथं च अस्माभिः इदं ज्ञातव्यं यत् अत्र प्रयोगे आङ् अस्ति, अत्र प्रयोगे आ अस्ति इति एतादृशः सर्वोऽपि निर्णयः अथवा इति ज्ञानम् अस्माभिः इतः अग्रे क्रियमाणेन विवरणेन ज्ञास्यते। आङ् यः ङित् अस्ति, यस्य आ अवशिष्यते, तस्य कः अर्थः? यः ङित् नास्ति तस्य च कः अर्थः? द्वयोः मध्ये कस्य च निपातसंज्ञा भवति, कस्य च न भवति इति च विषयः अस्माभिः अग्रे स्पष्टीकरिष्यते। सम्यक्। सद्यः पश्यन्तु किं कथयति व्याख्याता, तद् अवधानेन शृण्वन्तु। कथयति अनाङ् इत्यत्र ङकारानुबन्धस्य प्रयोजनम् आह, नाम तत्र ङकारानुबन्धः यः योजितः वर्तते, अर्थात् सूत्रे नाम निषेधः कृतः खलु, आङ् वर्जः नाम आङ्ं वर्जयित्वा, नाम आङ् इत्यस्य एकाचः निपातस्य प्रगृह्यसंज्ञा न भवति इति खलु उक्तम्। सः एकाचेव, यतः आ इत्येव अवशिष्यते। तर्हि तत्र ङकारः अनुबन्धसहितः कुतः पठितः? अनाङ् इति कुतः उक्तम्? अनः इत्यपि वक्तुं शक्यते स्म। अनः नाम न आ, अना तस्य, नैव, अनाः इत्यपि वक्तुं शक्यते स्म सूत्रे। पश्यन्तु सूत्रं किम् अस्ति, निपात एकाच अनाङ्, नाम अनुबन्धरहितम् अपि स्वीकृत्य पठितुं शक्नुवन्ति स्म सूत्रं। कथं? निपात एका जनाः अनाः, न आः अनाः, आ इत्यस्य प्रथमाविभक्तेः एकवचनं, यथा विश्वपाशब्दस्य विश्वपाः इति खलु भवति। तद्वद् अत्रापि सूत्रं निपात एका जनाः इति कुतः न पठितम्? किमर्थं तत्र ङकारः इतसंज्ञकः अपि पठितः? यतः कथञ्चित् आङ्ः अपि आ अवशिष्यते, आङ् भिन्नः यः अन्यः कश्चन निपातः अस्ति, केवलः आरूपः, तस्यापि आ इत्येव रूपं लभ्यते अस्माकं सविधे। अतः प्रकृते सूत्रे ङकारानुबन्धः कुतः पठितः, तस्य प्रयोजनं किम् इति चेत् तत्र
तत्रैव प्रयोजनम् अस्ति। एतेन ङित्करणेन अस्माकं महती काचित् स्पष्टता भविष्यति यत् आङ् आ अनयोः द्वयोः मध्ये कस्य निपातसंज्ञा भवति, कस्य च क्षन्तव्यः, कस्य प्रगृह्यसंज्ञा भवति, कस्य च प्रगृह्यसंज्ञा न भवति इति। एवं खलु? तादृशः सः विवेकः इदानीम् अग्रे अस्माभिः करिष्यते। यद्यपि विषयः स्पष्टः अस्ति, पश्यन्तु, अत्रैव व्याख्यायां प्रवेशात् पूर्वम् अत्रैव चिन्तयन्तु। सूत्रे यः ङित् अस्ति आङ्, तस्य प्रगृह्यसंज्ञायाः निषेधः कृतः, नाम तस्य प्रगृह्यसंज्ञा न भवति। तर्हि विषयः स्फुटः, नाम यः ङित् नास्ति आ इति, तस्य प्रगृह्यसंज्ञा तु भवत्येव। सम्यक् इति तु विषयः स्पष्टः। परन्तु कथं ज्ञातव्यम् उदाहरणेषु यत् अत्र आङ् अस्ति, अत्र आ अस्ति? सा युक्तिः तु अस्माभिः इदानीम् अग्रे ज्ञास्यते। कथयति? अनाङ् इत्युक्तेः इति मूले पश्यन्तु, नाम किं प्रयोजनम् उक्तं तत् पश्यन्तु। मूले अनाङ् इत्युक्तेः नाम सूत्रे अनाङ् इति या उक्तिः कृता वर्तते, तस्याः उक्तेः पञ्चमी अस्ति, नाम तस्याः उक्तेः कारणात् कथयति आकारः प्रगृह्यः एव, नाम आरूपः यः निपातः यः ङित् नास्ति तस्य तु प्रगृह्यसंज्ञा भवत्येव इति उक्तम्। सम्यक्। तर्हि विषयः स्पष्टः जातः। आङ् इति ङित् वर्तते, आ तस्य प्रगृह्यसंज्ञा न भवति, यः आ ङित् नास्ति केवलः अस्ति आ तस्य एव प्रगृह्यसंज्ञा भवति सूत्रे अनाङ् इति निषेधवशात्। समीचीनम्। उदाहरणानि पश्यामः। कथयति आ एवम् अस्ति खलु, आ एवं नु मन्यसे इत्यस्ति उदाहरणम्। तर्हि अत्र अस्मिन् उदाहरणे अस्य कः अर्थः? आ एवं नु मन्यसे नाम एवं रीत्या भवान् एतस्य विषयस्य अङ्गीकारं कुर्वन् अस्ति। कथयति तत्र अर्थं कथयति, पूर्वप्रक्रान्तवाक्यस्य अन्यथात्वद्योतकः अयम् आकारः। नाम पूर्वं किमपि वाक्यं यत् प्रक्रान्तं भवति, अथवा पूर्वं यत् किमपि वाक्यम् उक्तं भवति, तस्य वाक्यस्य अन्यथात्वद्योतकः अयम् आकारः वर्तते अस्मिन् उदाहरणे। कस्मिन् उदाहरणे? आ एवं नु मन्यसे। नाम इतोपि स्पष्टीकरणं कुर्वन् अग्रे कथयति, पूर्वम् इत्थं नामंस्थाः, इदानीं तु एवं मन्यसे इत्यर्थः। नाम पूर्वम् इत्थं नाम एवं रूपेण न अमंस्थाः, मन्धातोः तत्र मध्यमपुरुषस्य एकवचने अयं प्रयोगः अस्ति। लङि, सम्यक्, लङि वा लुङि क्वचित् इदं क्रियापदम् अस्ति, लङि प्रायः अमंस्थाः इति मन्धातुः अत्र भवति। अस्य विषये, अस्य क्रियापदस्य विषये
विस्तरेण वयं तत्र पठिष्यामः शब्दाधिकारप्रकरणे। अतः किं कथयति, पूर्वम् इत्थं न अमंस्थाः, नाम एवं पूर्वं भवान् न मन्यते स्म अथवा त्वं न मन्यसे स्म। मया अमंस्थाः इत्यत्र उक्तमेव यत् मध्यमपुरुषः अस्ति, एकवचनम् अस्ति, मन् धातुः अत्र वर्तते। मन्यते मन्यते इत्यत्र यः धातुः, सः धातुः अत्र अस्ति, भूतकालक्रियापदमिदं वर्तते। लोटि मध्यमपुरुषे एकवचने। पुनः पश्यन्तु, पूर्वम् इत्थम् अर्थात् पूर्वम् एवं प्रकारेण न अमंस्थाः अर्थात् न मन्यसे स्म त्वम्, इदानीं तु एवं मन्यसे इत्यर्थः। परन्तु अधुना तु त्वम् एवं रीत्या अस्य विषयस्य अङ्गीकारं कुर्वन् अस्ति, अथवा एतत् मन्यसे त्वम्, एवं खलु इति अर्थः वर्तते। कस्य? एवं नु मन्यसे। पूर्वमुक्तं तर्हि पश्यन्तु, प्रक्रान्तवाक्यार्थस्य अन्यथात्वद्योतकोऽयम् आकारः इति। नाम पूर्वं यत्किमपि केनापि वाक्यम् उक्तं, तस्य वाक्यस्य अभिप्रायस्य अन्यथात्वद्योतकः, नाम अन्यथात्वम् एव प्रतिपादयति कः? एषः आकारः। तर्हि एतादृशे अर्थे अयम् आ इति अत्र प्रयुक्तः वर्तते। समीचीनम्। एकम् इदम् उदाहरणम् अत्र प्रदत्तं। सम्यक्। अग्रे पश्यन्तु। एवं किल तत् कथयति। एवं किल तत् कथयति। स्मरणद्योतकोऽयम् आकारः। अत्र विद्यमानः यः वर्तते सः स्मरणद्योतकः वर्तते। नाम एवं सत्यम्, एवं खलु तत्, एवं खलु तत्, एवं किल तत्, किल अर्थात् खलु निश्चयार्थे उपयुज्यते। एवं किल तत्, स्मृतं सत्यं सत्यम् एवं। तर्हि उभयोः वाक्ये, नाम कस्मिंश्चित् प्रसङ्गे इत्थम् अस्माभिः उपयुज्यते एषः निपातः। तर्हि तत्र कस्मिन् अर्थे एषः निपातः उपयुज्यते तदुच्यते। नाम प्रथमे वाक्ये एवं नु मन्यसे, एतत् किञ्चन वाक्यं वर्तते। अत्र पूर्वं किमपि केनापि उक्तं, तस्य अन्यथात्वं प्रतिपादितं तेन जनेन, अतः तस्य कृते उच्यते एवं नु मन्यसे। तत्र मया मम मातृभाषा स्मर्यते, पहाडी भाषा। तत्र अस्य उपयोगः भवति, साक्षात् एवमेव भवति, एतेषु एव च अर्थेषु भवति। कदाचित् अन्यासु भाषासु अपि स्यात्, तत्र वदन्ति एवमपि तर्हि तत्र स्मरणे अपि भवन्ति, ठीक मैं बोल्या था, मैं करया था, नाम इति मम भाषायाम्। अथवा इयां बोलतु या इयां मान्तु, अर्थात् एवं तत्र ते प्रयोगाः मया साक्षात् स्मर्यमाणाः वर्तन्ते अधुना। अतः संस्कृतादेव सा व्यवस्था लोके अपि वर्तते, अन्यासु अपि भाषासु निश्चयेन स्यादेव। यतः समग्रापि संस्कृतिः संस्कृतमयसंस्कृतिः पूर्वम् आसीत्, सार्वभौमिकी आसीत्। अतः संस्कृतस्य तत्र वर्चस्वं तत्र सर्वत्रापि अस्ति एव, तस्य च विद्यमानता सर्वत्रापि वर्तते एव, सा च अक्षुण्णा वर्तते, सर्वदा स्थास्यति, सर्वदा च आसीत्। अस्तु, तर्हि तदेव अत्र कथयन् अस्ति। नाम प्रक्रान्तवाक्यार्थस्य, नाम पूर्वं प्रक्रान्तम् अथवा प्रवृत्तं यद् वाक्यं, तस्य वाक्यस्य अन्यथा द्योतकत्वम् अत्र आकारस्य वर्तते पूर्वस्मिन् वाक्ये। कस्मिन्? एवं नु मन्यसे, अर्थात् पूर्वम् एवं न मन्यसे स्म, इदानीं तु एवं मन्यसे। नाम इदानीं तु पूर्वम् अन्यथा मन्यसे स्म, पूर्वं यदुक्तं तन्न मन्यसे स्म, अधुना तु अन्यथा मन्यसे इति अर्थः। सम्यक्।
द्वितीयं वाक्यम् आ एवं नु आ एवं किल तत् एवं सत्यं खलु एवं खलु तत् इति अस्मिन् वाक्ये यः आ अस्ति सः स्मरणद्योतकः वर्तते। सम्यक्। तर्हि कथयति। इदानीम् अस्माकं जिज्ञासा जायते उदाहरणद्वयमपि दृष्ट्वा। का जिज्ञासा जायते इति चेत् अयं यः आ वर्तते सः ङित् वा अङित् वा? तत् कथयति अग्रे। इह उभयत्रापि नाम उदाहरणद्वये अपि आकारस्य ङित्वाभावात् न पर्युदासः इति। नाम प्रकृते आ इति यः वर्तते सः ङित् नास्ति, सः अङित् अस्ति। अङित् च यः वर्तते तस्य तु प्रगृह्यसंज्ञायाः निषेधः न उक्तः। यः ङित् वर्तते आङ् तस्य एव प्रगृह्यसंज्ञायाः निषेधः उक्तः। कुतः? अनाङ् इति। प्रकृते यः आ सः ङित् न, सः अङित् अङित् अस्ति इति कृत्वा एव तस्य तत्र प्रगृह्यसंज्ञा भवति। सम्यक्। अतः प्रगृह्यसंज्ञा भवति चेत् प्रकृतिभावः अपि भवति। अतः एव आ एवम् इत्यत्र वृद्धिः न भवति। ऐवं नु मन्यसे इति भवति स्म अन्यथा। एवमेव आ एवं किल तत् इत्यत्रापि वृद्धिः न भवति, अपि तु प्लुतप्रगृह्या अचिनित्यम् इत्यनेन सूत्रेण तत्र प्रगृह्यसंज्ञा एव भवति इत्यर्थः। सम्यक्। अग्रे कथयति। ङित्विति नाम ङित्तु आकारः प्रगृह्यो न भवति। मूले उक्तं खलु ङित्तु न प्रगृह्यः इति। नाम ङित् यः वर्तते आकारः तस्य प्रगृह्यसंज्ञा न भवति इत्युच्यते। कुतः? अनाङ् इति पर्युदासात् इत्यर्थः। नाम अनाङ् इति पर्युदासः नाम पर्युदासः नाम निषेधः। भवन्तः स्मरेयुः अनचि च इति सूत्रपठनवेलायाम् अस्माभिः प्रसज्यप्रतिषेधः पर्युदासप्रतिषेधः इति द्विविधः प्रतिषेधः पठितः। सद्यः सः विषयः स्मरणे नास्ति, तर्हि प्रकृते पर्युदासः इत्यस्य निषेधः इति अर्थः बुद्धौ स्थापनीयः। यदि बुद्धौ सद्यः पर्युदासप्रसज्ययोः विवेकः नास्ति तर्हि एकवारं गत्वा पुनः अनचि च इत्यत्र द्रष्टुं श्रोतुं वा शक्नुमः। समीचीनम्। कथयति अग्रे। ईषदुष्णम् ओष्णम् इति कथयति। आ उष्णम् इत्यत्र आकारस्य ङित्वात् प्रगृह्यत्वाभावे सति नाम आ उष्णम् इति वाक्यं। तत्र आ आङ् अस्ति, सत् आङ्ः एव आ अवशिष्टः तत्र वर्तते। तस्य च प्रगृह्यसंज्ञा भवति। नैव तस्य च स च ङित् अस्ति, ङित्वात् प्रगृह्यसंज्ञा न भवति। कुतः? अनाङ् इति निषेधवशात्। तर्हि कथयति आ उष्णम् इत्यत्र आकारस्य ङित्वात् प्रगृह्यत्वाभावे नाम प्रगृह्यसंज्ञा अस्य नास्ति इति कृत्वा प्रगृह्यत्वाभावे सति आद्गुणः नाम अनेन गुणः भवति, गुणसंज्ञा भवति इत्यर्थः। सम्यक्। अतः आ उष्णम् ओष्णम् इति रूपम् अत्र सिद्ध्यति। सम्यक्। अत्र अस्य प्रगृह्यसंज्ञा न भवति। उत्तमम्। तर्हि अधुना जिज्ञासा जायते यत् प्रयोगेषु कथं जानीमः अत्र आ ङित् अस्ति अत्र आ ङित् नास्ति। यतः
यावत्पर्यन्तम् एवं निर्णयः न भविष्यति यत् अयम् आ ङित् अस्ति अथवा अयम् आ अङित् अस्ति, तावत्पर्यन्तं तत्र कथं निर्णयं करिष्यामः? एवं खलु? तर्हि तत्र सरलः एकः उपायः तु भवति। कः? यत्र वयं सन्धिकार्यं न पश्यामः तत्र जानन्तु एषः आ अङित् अस्ति। एवं खलु? यत्र वयं सन्धिकार्यं पश्यामः, यथा ओषणम् इत्यत्र, तत्र जानन्तु आम् अत्र आ ङित् अस्ति। अतः कुतः? यतः अस्य तु प्रगृह्यसंज्ञायाः निषेधः उक्तः अस्ति। प्रगृह्यसंज्ञायाः निषेधादेव अत्र नाम प्रकृते गुणः प्रवर्तते, प्रकृतिभावः न भवति इत्यर्थः। इति एकः प्रकारः। परन्तु यदि अस्माभिः स्वयं व्यवहारः कर्तव्यः, एतत्तु केनचित् प्रयोगः कृतः तदा एतद् दृष्ट्वा ज्ञातुं शक्नुमः। परन्तु वयं स्वयं क्व सन्धिं कुर्मः, क्व प्रगृह्यसंज्ञां कुर्मः? अर्थात् वयं कस्याम् अवस्थायां तत्र आङं स्वीकृत्य सन्ध्यभावं कुर्मः, कस्यां च अवस्थायाम् अथवा कस्मिन् अर्थविशेषे एतम् आङम् अङितं स्वीकृत्य प्रगृह्यसंज्ञां कुर्यामः। तादृशः विवेकः अस्माकम् अपि भवेदेव खलु? तदेव व्याख्याता अग्रे कथयन् अस्ति। पश्यन्तु, ननु प्रयोगदशायां ङकारस्य अश्रवणात्, नाम प्रयोगेषु तु अयं ङकारः न श्रूयते, अतः ङकारस्य अश्रवणात् किं कथयति? ङकारस्य अश्रवण अविशेषात्, ङकारस्य श्रवणं न भवति, अतः तत्र न ज्ञायते क्व एषः ङित् अस्ति क्व च अङित् अस्ति। कथयति? ङिदङिद्विवेकः, नाम ङित् अङित् विवेकः, नाम क्व एषः ङित् वर्तते क्व एषः अङित् वर्तते इत्यस्य तत्र नाम अस्य विवेकः कथं तत् पृच्छति अग्रे। ङिदगिद्विवेकः कथम् इत्यतः, नाम अस्य विवेकः कथम् अस्माभिः कर्तव्यः इत्यतः आह। अतः कथयति किं? तत्र मूले पश्यन्तु, वाक्यस्मरणयोरङित्, नाम वाक्ये अपि च स्मरणे एषः आयः वर्तते सः अङित् भवति। वाक्यमित्यनेन कः अर्थः ग्राह्यः? पश्यन्तु, वाक्यार्थस्य अन्यथात्वम् इति वाक्यस्मरणयोरङित् इति यद् मूले उक्तं खलु, तत्र अर्थद्वयम् उक्तं, वाक्यार्थः स्मरणार्थश्च। तत्र वाक्यस्य अर्थः वाक्यार्थः, वाक्यार्थेन किं ग्राह्यं? तदेव अस्माभिः पूर्वमपि पठितमासीत् खलु, प्रक्रान्तवाक्यार्थस्य अन्यथात्वे, नाम प्रक्रान्तं यद्वाक्यं तस्य अन्यथार्थत्वस्य अथवा अन्यथात्वप्रतिपादनसन्दर्भे अथवा अन्यथात्वे गम्यमाने इति एकः अर्थः। तच्च अन्यथात्वं कथं भवति इति उदाहरणेषु अस्माभिः उपरि दृष्टमेव। अग्रे कथयति, स्मरणे च, द्वितीये वाक्ये तत्र दृष्टं खलु, एवं किल तत्, तत्र स्मरणम् अस्ति। स्मरणे च अयम् आ अङित् भवति इति एकः नियमः। यथा वयम् उपरि उदाहरणयोः पश्यन्तः एव स्मः, अतः एव च तस्य प्रगृह्यसंज्ञा अपि अस्माभिः कृता, अतः एव प्रकृतिभावः अपि जातः, अतः एव आ एवं नु मन्यसे आ एवं किल तत् इत्यत्र सन्धिकार्यमपि न जातम्। अग्रे कथयति, अन्यत्र ङित् इति विवेकः, नाम एतदर्थद्वयं विहाय अन्यः यः कोऽपि अर्थः यदि अस्ति तत्र एषः यः आरूपेण दृश्यमानः श्रूयमाणो वा वर्तते सः ङिदेव। एवं खलु? अतः तत्र
अन्यः अर्थः नाम ईषदर्थः तदेव कथयति। यच्च अस्माभिः दृष्टम् ईषद् उष्णम् ओष्णं तदेव कथयति। ईषदाद्यर्थे ङिति विवेकः। नाम ईषदादयः केचन अर्थाः ये वाक्यस्मरणार्थभिन्नार्थाः सन्ति। वाक्यस्मरणार्थानाम् अपेक्षया भिन्नार्थः यः वर्तते तेषु यः प्रयुक्तः ईषदादिषु यदि प्रयुक्तः अस्ति तर्हि तत्र एषः ङिद् भवति। ङिति तु ङितः तु अस्य प्रगृह्यसंज्ञा न भवति इति। तत्र कुतः न भवति? अनाङ् इति निषेधात् अथवा पर्युदासात् इति विवेकः। मूले उक्तं खलु इति विवेकः, अर्थात् एवं रीत्या कथयति व्याख्याता भेदः अवगन्तव्यः इत्यर्थः। कथम् एते अयं नियमः कुतः स्वीकृतः ग्रन्थकारेण? किं मनसा परिकल्प्य इदमुच्यते वा इति चेत् न। तत्र भाष्यं प्रमाणं भवति, अस्माकं ऋषिः प्रमाणं भवति, ऋषिवचनं प्रमाणं भवति। अतः एव किम् उक्तवान् मङ्गलाचरणे? मुनित्रयं नमस्कृत्य तदुक्तीः परिभाव्य च, नाम तेषाम् उक्तीः सम्यक् विचिन्त्य ज्ञात्वा विज्ञाय अयं ग्रन्थः मया रच्यते। अतः मूले यदुक्तम् उक्तवान् वाक्यसमरणयोरङित् अन्यत्र ङित् एतत् सर्वं महाभाष्यादेव गृहीतम्। अपि च न किमपि अत्र नूतनं ग्रन्थे अथवा ऋषेः अभिप्रायविरुद्धं ग्रन्थे अस्ति इति ग्रन्थकारस्य काचित् प्रतिज्ञा अस्ति मङ्गलाचरणे। यद्यपि बहु किमपि भाष्यविरुद्धं भाष्ये असङ्गतमपि वर्तते, तत् सर्वं सद्यः न कथयामः, सः विषयः उद्ग्रन्थस्य विषयः भवति। तथापि प्रायशः 99% अथवा 98% वा सर्वं मुनित्रयाभिमतमेव वर्तते, तत्र नास्ति क्लेशः। परन्तु क्वचित् तथा अस्ति, तद्भवत्येव, मानवः खलु, अतः निश्चयेन दोषकरणं मानवस्य स्वभावः भवत्येव। ते च दोषाः यदि सूक्ष्मतया ज्ञातव्याः तर्हि नागेशः पठनीयः, तस्य प्रौढग्रन्थः पठनीयः, अथवा पण्डितराजजगन्नाथस्य प्रौढमनोरमा कुचमर्दनी इति तत्र व्याख्या अथवा सः ग्रन्थः पठनीयः, तदा ज्ञायते दोषाः क्व। परन्तु एतादृशे सर्वेपि खण्डनमण्डनप्रपञ्चे अस्माभिः ऋषिसम्मतं यत् तदेव ग्राह्यं। यत्र कलहः अथवा वृथा कालयापनम् इति पश्यामः उद्ग्रन्थेषु, तत्तु त्यक्त्वा वेदोन्मुखैः भाव्यं। व्याकरणं ग्राह्यम्, अवश्यं ग्राह्यं, परन्तु वेदोपकाराय, एवं खलु, वेदेन उपकारः यथा भवेत् सर्वेषां, तदर्थम् अस्माभिः तत्र व्याकरणं ग्राह्यं। तदर्थं न्यूनातिन्यूनं नव्यक्रमे कौमुदी, स्वरान्ता नाम आन्ता, प्राचीनक्रमे च काशिका अवश्यं पठनीया एव। तदुत्तरं विशेषजिज्ञासायै महाभाष्यादयः उद्ग्रन्थाः अपि द्रष्टव्याः। अन्यथा वेदाय यावत् अपेक्षितं तावत्तु काशिकाकौमुदीभ्यां लभ्यते एव, वेदार्थकरणाय भवतु। तर्हि कथयति तथा च भाष्यं, नाम भोः भाष्ये तत्र प्रतिपादितम् अस्ति, भाष्यातेव अयं सिद्धान्तः स्वीकृतः। एवञ्च निपात एकाजनाङ् इति सूत्रे प्रसिद्धा काचित् कारिका अथवा भाष्यस्य श्लोकः एवं भवति। कथं भवति तत् पठति अग्रे व्याख्याता। ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातङ्गितं विद्यात् वाक्यस्मरणयोरङित्। पश्यन्तु, सरलः अर्थः अस्ति श्लोकस्य। नाम ईषदर्थे क्रियायोगे मर्यादायाम् अभिविधौ च
यः अस्ति एषः प्रयुक्तः नाम एषु एषु अर्थेषु नाम एते अर्थाः यत्र प्रसङ्गे वर्तन्ते तत्र एषः यः आत् नाम आकारः यः प्रयुक्तः वर्तते तत्र एतम् आतं नाम यः आरूपेण दृश्यमानः वर्तते तत्र एतं ङितं विद्यात् नाम तत्र एषः ङित् अस्ति। यथा अस्माभिः उदाहरणं दृष्टमेव आ उष्णम् ओष्णं तत्र ईषदर्थे अस्ति प्रयुक्तः। ईषदर्थः तत्र कुतः तत्तु प्रसङ्गानुरोधेन ज्ञातव्यः। तत्र कः प्रसङ्गः किं प्रकरणं प्रसङ्गानुरोधेन तत्र निर्णयः कर्तव्यः। समीचीनं। ततः कथयति एतमादम् इदं विद्यात् वाक्यस्मरणयोर्ङित् नाम वाक्यार्थे गम्यमाने स्मरणार्थे च गम्यमाने। वाक्यार्थेन तत्र किं ग्राह्यमिति उक्तवानेव व्याख्याता पूर्वं स्पष्टीकृतवानेव प्रक्रान्तवाक्यार्थस्य अन्यथात्वद्योतने अन्यथात्वप्रकटने अपि च स्मरणे इति अर्थद्वये एव अयम् आ अङित् ततः अन्यत्र अयम् आ ङित्। अतः ये अर्थाः ईषदादयः अर्थाः उक्ताः तेषु अर्थेषु अयम् अङित् भवति न तेषु अर्थेषु अयं ङित् भवति। ङित् च यत्र भवति तत्र अस्य प्रगृह्यसंज्ञा न भवति। कुतः अनाङ् अर्थात् निपात एकाजनाङ् इति निषेधवशात्। यत्र च अयं ङित् भवति तत्र तु अस्य प्रगृह्यसंज्ञा भवत्येव। आ एवं नु मन्यसे आ एवं किल तत् इत्यादिषु। सम्यक्। अतः भाष्ये पठितेन श्लोकेन अस्माकम् अयं विवेकः भवति इत्यर्थः। सम्यक्। अग्रे कश्चन इतोपि विशिष्टः विचारः एतत् सूत्रसम्बद्धः व्याख्यात्रा अस्ति उच्यमानः। किं कथयति तत् पश्यन्तु। एकः अच् यस्य इति बहुव्रीहिस्तु नाश्रितः। कस्मिन् पदे? एकाच्। तत्र समासः कः कृतः? एकश्चासौ अच्च कर्मधारयः समासः आश्रितः। तत्र बहुव्रीहिः नाश्रितः। यदि बहुव्रीहिसमासं कथयेम तर्हि कथं विग्रहः स्यात्? एकः अच् यस्य एवं खलु। एकः अच् यस्य इति यदि बहुव्रीहिम् आश्रयेम तर्हि नूनमेव अनिष्टानि रूपाणि लभ्यन्ते। तेन प्रेदम् इति रूपं न सिद्ध्येत्। पश्यन्तु तत्र प्र इदम् इत्यवस्थायां गुणः भवति। प्रेदं प्र इति निपातः अस्ति। अयञ्च निपातः प्रादिषु पठितः अस्ति। प्रादिनामपि निपातसंज्ञा अस्ति एव अस्माभिः पूर्वं पठितम्। अतः प्र इदम् इत्यत्र यः प्र इति निपातः अस्ति खलु सः एकाच् स्यात् यदि बहुव्रीहिसमासं वयं कुर्मः। एकः अच् यस्य सः एकाच् इति यदि वदामः तर्हि प्रकृते प्र इति एकाच् स्यात्। परन्तु यदि तु कर्मधारयं कुर्मः एकश्चासौ अच् च तथा कर्मधार्ये कृते प्र इत्यस्य प्र इति एकाच् न स्यात्। कुतः? यतः अस्मिन् प्र इति निपाते एकः एव अच् नास्ति। अत्र तु प अस्ति, रेफः अस्ति, अपि च अ अपि अस्ति। केवलः अरूपः एषः निपातः नास्ति। अत्र तु त्रयः वर्णाः वर्तन्ते। अतः
अतः एव अत्र एकाच् इति सूत्रे विद्यमाने एकाच् इति पदे कर्मधारयः आश्रीयते, न तु बहुव्रीहिः आश्रीयते। बहुव्रीहिः यदि स्यात् तर्हि प्र इत्यपि तत्र एकाच् स्यात्, तेन तस्यापि प्रगृह्यसंज्ञा स्यात्, तेन प्र इदम् इत्यत्र सन्धिकार्यं न स्यात्। प्र इदम् इति विभज्य एव रूपं सर्वदा व्यवहर्तव्यं स्यात्, परन्तु सन्धिकार्यं तत्र भवतु एतदर्थं तस्य प्रगृह्यसंज्ञा न भवति। प्रगृह्यसंज्ञा कुतः न भवति इति चेत् कर्मधारयाश्रयणेन एव, न तु बहुव्रीहिः तत्र क्रियते। तदेव उक्तवान्, पश्यन्तु व्याख्याता, एकः अच् यस्य इति बहुव्रीहिस्तु नाश्रितः। तथा सति प्रेदम् इत्यादौ अतिप्रसङ्गात्, नाम प्रेदम् इत्यादिषु प्रयोगेषु अतिप्रसङ्गः स्यात्, अर्थात् अतिव्याप्तिः स्यात्, अनिष्टानि रूपाणि लभ्येरन् इति। मित्राणि, एतावान् विशेषः निपात एकाजनाङ् इति सूत्रस्थः वर्तते। अस्मिन् पाठे तावत् वयम् एतदेव सूत्रं पठितवन्तः। अत्रैव अस्य पाठस्य उपसंहरणं क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्य अच्सन्धिप्रकरणस्य चतुष्षष्टितमः पाठः अथवा चतुष्षष्टः पाठः समाप्तिं गतः, सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।